अम्बे अम्बिकेम्बालिकेन वानयति कश्चनु सोऽसत्यशवकाः सुभदरिकां गां वीरवासिनीम् अक्षस्रकपरशुङ्गदेषु कुलिशौ पद्मौ धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजौ घण्टां सुराभाजनौ शूलं पाशसुदर्शने च ददते हस्तैः प्रसन्नाननां सेवे सैरिभमर्दिनीमिहमहां लक्ष्मीं सरोजस्थितां गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। सायं पूजनार्थे ध्यानम् आवाहनं समर्पयामि। त्वां गन्धर्वा अघनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघदे सोमो राजा विद्वान् यक्ष्माद्मुच्योतु चन्दनं समर्पयामि। अक्षन्नमी मदन्दह्यवप्रिया अधूगतु अस्तु घतस्वभानवो विप्राणयामतिजोजान् विन्द्रति हरि अक्षदान् समर्पयामि। अहिरीव भोगैः परजेति बाहुञ्जायां हेतिं परिबाधमानः हस्तकनो विषवान् वयोनानिपितवान् पुमान् पुमाकुसम् परिपातु विषवताः हरिद्रादि कुङ्कुमनाना परिमल सकल सौभाग्य द्रव्याणि समर्पयामि। सेवन्तिका बकुलचम्पकपाटलाब्जै पुन्नागजाति करवे रसालपुष्पैः बिल्वप्रवाल तुलसी दलमालतीभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायंकाले महानैवेद्यं निवेदयामि।